इन्द्रो मयि प्रजामहीन्द्रः प्रजामिति प्रजां मयीन्द्र इन्द्रो मयि मयीन्द्र इन्द्रियमिन्द्रियमिन्द्रो मयि मयीन्द्र इन्द्रियम् इन्द्र इन्द्रियमिन्द्रियमिन्द्र इन्द्र इन्द्रियं ददातु ददात्विन्द्रियमिन्द्र इन्द्र इन्द्रियं ददातु इन्द्रियं ददातु ददात्विन्द्रियमिन्द्रियं ददातु ददातु इति ददातु। हरिः ओमस्य देवदेवस्यादिदेवस्य श्रीवल्लभाम्बिका समेत महाशक्ति विघ्नेश्वर स्वामिनः मङ्गलमहोत्सव षष्ठमदिवस सायङ्काल श्री सुब्रह्मण्य परमेश्वर स्वामिनः यागदर्शनकाले अहमनसा वक्त्या वेदोक्तमन्त्र लाजपुष्पाञ्जलिं समर्पयामि।